नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। कोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुर्लोकोत्तरकीर्तिरेव कामाक्षि। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। भवतु। अस्माभिः तत्र किं चिन्तितम्? आत्मेति तूपगच्छन्ति ग्राहयन्ति च इत्यधिकरणम् आरभ्य अस्माभिः चिन्तितं किञ्चिदिव। नाम परमात्मतत्त्वोपदेशेषु तत् परमात्मतत्त्वम् आत्मेति ग्राह्यं वा अथवा आत्मभिन्नमिति ग्राह्यं वा इति तत्र चर्चा आरब्धा। तत्र पूर्वपक्षिणः वदन्ति आत्मभिन्नत्वेनैव ग्राह्यं, यतः जीवः अपहतपाप्मत्वादि विलक्षणः, परमात्मा तु अपहतपाप्मत्वादि गुणकः। एवञ्च परमात्मनः जीवत्वं वा जीवस्य परमात्मत्वं वा न सम्भवति। अतः अनयोः परस्पर ऐक्य असम्भवात् अत्र उपदेशेषु आत्मभिन्नत्वेनैव ग्रहणं कर्तव्यम्। अत्र सालग्रामे विष्णुः इतिवत् जीवे परमात्मतत्त्वं सम्पाद्य केवलम् उपासना मात्रं कर्तव्यं, तत्र वस्तुतः अभेदो नास्ति इति पूर्वपक्षः। एवं पूर्वपक्षे सति तत्र सिद्धान्तः एवम् उच्यते, आत्मेति तूपगच्छन्ति ग्राहयन्ति च सूत्रम्। आत्मेति तु उपगच्छन्ति ग्राहयन्ति च इति। अत्र उपगच्छन्ति इत्युक्तौ स्वीकुर्वन्ति तथा अनुभवन्ति इति। ग्राहयन्ति इत्युक्तौ बोधयन्ति। ग्रहणं नाम ज्ञानं खलु। ग्रहणशब्दस्य ज्ञानम् इत्यर्थः। गृह्यते इति वदन्ति खलु, इन्द्रियेण गृह्यते नाम ज्ञायते इति ज्ञानार्थे ग्रहणशब्दार्थः वर्तते। एवञ्च ग्राहयन्ति इत्युक्तौ बोधयन्ति। किमिति बोधयन्ति? आत्मत्वेन बोधयन्ति, आत्मत्वेन गृह्णन्ति, आत्मत्वेन ग्राहयन्ति च। कं? परमात्मानं। सम्यक्। एवञ्च वेदे तादृशवाक्यानि श्रूयन्ते। कीदृशानि इत्युक्तौ परमात्मानम् आत्मत्वेन केचन अनुभवन्ति, बोधयन्ति च इति। तदेव अत्र वदन्ति, आत्मेत्येव परमेश्वरः प्रतिपत्तव्यः। तथा हि परमेश्वरप्रक्रियायां जाबालाः आत्मत्वेनैव एतम् उपगच्छन्ति। जाबालोपनिषत् इति। जाबालोपनिषदि एवं मन्त्रः वर्तते, त्वं वा अहमस्मि भगवो देवते, अहं वै त्वमसि भगवो देवते इति। अत्र पश्यतु, त्वं वा अहमस्मि भगवो देवते, हे देवते, त्वं वा अहं, त्वम् अहमेव अस्मि, तथैव त्वम् अहमस्मि, तदनन्तरम् अहं वै त्वमसि, अहं त्वमसि, त्वम् अहमस्मि इति परस्परविनिमयरूपेण परस्परैकत्वम् अत्र सूच्यते। तेन किं ज्ञायते? यदि अत्र उपासना मात्रं विधातव्यं तर्हि किं वक्तव्यम् इत्युक्तौ जीवे आत्मदृष्टिः कर्तव्या। तत्र इतोपि अग्रे आगच्छति, अग्रे वा पूर्वं वा कुत्रचित् आगतम्, अत्रैव आगच्छति इति मन्ये। यत्र भेदे सत्यपि उपासनार्थं केवलम् अभेदः एकत्वं कल्प्यते, तत्र इति शब्दप्रयोगः वर्तते। पश्यतु, यथा मनो ब्रह्मेत्युपासीत इति वर्तते। मनः ब्रह्म इति उपासीत। तत्र
इति शब्दश्रवणात् अस्माभिः ज्ञातव्यं मनः ब्रह्म नास्ति, अपि तु ब्रह्मदृष्ट्या उपासनं कर्तव्यं। तथा सालग्रामः विष्णुरिति उपासनीयः इत्युक्तौ तत्र इति शब्दश्रवणात् विष्णुरिति इति शब्दश्रवणात् तत्र भेदे सत्यपि अभेदम् आरोप्य कल्पयित्वा उपासना कर्तव्या इति ज्ञायते। किन्तु अत्र तथा नास्ति। तत्र किमस्ति, परस्परविनिमयरूपेण वर्तते, नाम परस्परं मिलित्वा एकत्ववत् तथा भाति। त्वं वा अहमस्मि, अहं वै त्वमसि इति रीत्या तत्र एकत्वमेव दृढीक्रियते। अतः अत्र मुख्यमेव एकत्वं ज्ञातव्यम्। एवञ्च परमात्मानं कथं ग्राह्यम्, आत्मत्वेनैव परमात्मा ग्राह्यः इति सिद्धान्तः। तथा अन्येपि अन्यत्र अहं ब्रह्मास्मि, अत्र अहं ब्रह्म अस्मि इति उपासयिता इति नास्ति, इति शब्दः नास्ति, अहं ब्रह्मास्मि इत्येव वाक्यम्। इत्येवमादयः आत्मत्वोपगमाः द्रष्टव्याः। अत्र सूत्रे उक्तं खलु, आत्मत्वेन उपगच्छन्ति, उपगच्छन्ति नाम अनुभवन्ति। स्वानुभवः पंडितानां, नाम तत्र पंडितानां स्वानुभवम् अनुवदति श्रुतिः, प्रदर्शयति केवलं। नाम पंडिताः इत्युक्तौ आत्मतत्त्वविदः ये सन्ति, आत्मतत्त्वविदाम् अनुभवः कीदृशः भवेदिति अनुकृत्य श्रुतिः एवं प्रदर्शयति। अहं वै त्वमस्मि भगवो देवते, त्वं वा अहमस्मि इति रीत्या आत्मत्वेन ते अनुभवन्ति, अहं ब्रह्मास्मि इति अनुभवन्ति। सम्यक्। ग्राहयन्ति च आत्मत्वेनैव ईश्वरं वेदान्तवाक्यानि। एषत आत्मा सर्वान्तरः, एषत आत्मान्तर्याम्यमृतः, तत्सत्यं स आत्मा तत्त्वमसि इत्यादीनि। सत्यम् अत्र सर्वत्रापि तत्सत्यं स आत्मा तत्त्वमसि, एष ते आत्मा सर्वान्तरः, तव आत्मैव सर्वान्तरः न अन्यः इति इतरनिषेधपूर्वकं जीवात्मनः एव परमात्मत्वम् उपदिशति श्रुतिः। अतः अत्र उपगच्छन्ति ग्राहयन्ति च इत्यनेन ज्ञातव्यम् अनयोः एकत्वमेव वर्तते, एवञ्च परमात्मानम् आत्मत्वेनैव ग्राह्यं भवति। यदुक्तं प्रतीकदर्शनमिदं विष्णुप्रतिमान्यायेन भविष्यति इति, तदयुक्तं गौणत्वप्रसङ्गात् वाक्यवैरूप्याच्च। अस्माभिः चिन्तितं खलु, तदेव वदन्ति। इदानीं प्रतीकोपासनवत्, यथा सालग्रामः विष्णुः इति उपासितव्यः इतिवत्, प्रकृतेऽपि जीवः परमात्मा इति उपासनीयः इतिवत् न वक्तव्यं। कुतः? गौणत्वप्रसङ्गात् वाक्यवैरूप्याच्च। उपासनाविधायकवाक्येषु तत्त्वबोधकवाक्येषु च किञ्चिदिव वैलक्षण्यं भवति। तद्वैलक्षण्यं किमिति इदानीं प्रदर्शयन्ति, पश्यतु। यत्र हि प्रतीकदृष्टिः अभिप्रेयते सकृदेव तत्र वचनं भवति, यथा मनो ब्रह्म आदित्यो ब्रह्म इत्यादि। उपासनाविधानं यत्र अभिप्रेतं तर्हि एकदैव उपन्यासः भवति, मनो ब्रह्म आदित्यो ब्रह्म इति। पुनः पुनः पौनःपुण्येन मनो ब्रह्म इति उपन्यासः न भवति, एकवारमेव तत्र विधिः श्रूयते। सम्यक्। इह पुनस्तु अहमस्म्यहञ्च त्वमसि इति इत्याह। अत्र पश्यतु, वाक्यवैरूप्यम् एवं दृश्यते। त्वम् अहमस्मि, अहं त्वमसि इति पौनःपुण्यं तत्र तात्पर्यं दर्शयति श्रुतिः। अन्यत्र तु मनोब्रह्म इत्यत्र तु तात्पर्यं न दर्शयति। इतोपि तत्र इति शब्दोपि वर्तते, तद् अग्रे वदन्ति। मनोब्रह्म इति उपासीता इति शब्देन तत्र भेदं दर्शयति श्रुतिः। अत्र तु तथा भेदो नास्ति, किञ्च पौनःपुण्येन तात्पर्यमपि दर्शयति। इदानीं कश्चन भाषणवेलायां पौनःपुण्येन कञ्चन विषयं वदति चेत् तस्मिन् विषये तस्य तात्पर्यमस्ति इत्येव खलु ज्ञायते। वयं प्रकृतेऽपि वेदस्य पौनःपुण्येन अभ्यासेन तात्पर्यं ज्ञातुं शक्यते। अतः प्रतीकश्रुतिवैरूप्यात् अभेदप्रतिपत्तिः। प्रतीकश्रुत्यपेक्षया, नाम प्रतीकोपासनादिकं वर्तते खलु। इयं प्रतिमा गणपतिः, इयं प्रतिमा विष्णुः इति सर्वत्रापि भेदे सत्यपि तत्र केवलं उपासनामात्रविधानार्थं क्रियते। अत्र तु तथा नास्ति, अत्र वाक्यवैरूप्यदर्शनात्।
अभेदः ऐक्यमेव अत्र ग्राह्यं भवति। सम्यक्। भेददृष्ट्यपवादाच्च किञ्च अन्यत्र मनोब्रह्मेत्युपासीता इत्यादिषु कुत्रापि भेददृष्टेः निन्दा न दृश्यते। यदि मनोव्यतिरेकेण ब्रह्म पश्यति नाम मनो मनोभिन्नतया ब्रह्म यदि पश्यति तर्हि एवं स्यात् दुष्टं भवति इति निन्दा कुत्रापि न दृश्यते। मनोब्रह्मेत्युपासीता उपासनं विधाय श्रुतिः अन्यत्र गच्छति, उपास्य निरूपणार्थं गच्छति, किन्तु तत्र मनसः ब्रह्मणश्च भेददृष्टिं न अपवदति, न निषेधति, किन्तु अत्र तथा वर्तते भेददृष्ट्यपवादाच्च। पश्यतु, तथा हि अथ योन्यां देवताम् उपास्ते अन्योसावन्योऽहमस्मि इति न स वेद इति। आत्मतत्त्वम् उपदिश्य नाम अहं वै त्वमसि, अहं वै त्वं वा अहमस्मि, अहं वै त्वमसि इति ऐक्यम् उपदिश्य अनन्तरं तत्रैव श्रुतिः एवम् उपदिशति। अथ यः अन्यां देवताम् उपास्ते अन्योसावन्योऽहमस्मीति, अन्यः असौ परमात्मा अन्यः, अहमन्यः इति अन्यां देवतां यदि उपास्ते तर्हि सः न वेद, सः नैव ज्ञातवान् इत्येव आगच्छति, पर्यवसिति इति। तत्र भेददृष्टिनिषेधपूर्वकम् ऐक्यम् उपदिशति श्रुतिः, किन्तु प्रतीकोपासनवेलायां तु तथा नोपदिशति। अतः प्रतीकोपासना वैलक्षण्यम् अत्र ज्ञातुं शक्यते। मृत्योस्स मृत्युमाप्नोति य इह नानेव पश्यति, बृहदारण्यके वर्तते, कठोपनिषद्यपि वर्तते। यः जीवः इह आत्मनि नाना इव वेद भेदं यदि पश्यति तर्हि मृत्योः मृत्युमाप्नोति, एकवारं मृत्युं प्राप्य पुनः मृत्योः मृत्युमेव प्राप्नोति। मृत्योः मृत्युम् इति अत्र संसार नाम जन्म जरा मरण प्रवाह रूपे संसारे एव इतस्ततः अटति, बहिः न गच्छति, मुक्तो न भवति, मृत्योः मृत्युमेव आप्नोति इति तत्र भेददृष्टेः निन्दा श्रूयते। सम्यक्। सर्वं तं परादाद् योऽन्यत्र आत्मनः सर्वं वेद इत्येवमाद्या भूयसी श्रुतिः भेददर्शनम् अपवदति। सर्वं तं परादाद् यः अन्यत्र आत्मनः सर्वं वेद, यः जीवः आत्मनः अन्यत्र नाम आत्मनः भिन्नत्वेन सर्वं वेद, आत्मभेदेन सर्वं वर्तते, इदं सर्वं दृश्यमानम् इदं सर्वम् आत्मभिन्नम् इति यः वेद सः किं भवति? सर्वं तं परादात्, सर्वमपि तं त्यक्त्वा गच्छति। इदानीं लौकिकानां किमपेक्षते? लौकिकं धनपुत्र धान्यादिकं सर्वम् अपेक्षते। यदि इदं सर्वं ब्रह्मभिन्नमिति सः विजानाति तर्हि सर्वं तं त्यक्त्वा गच्छति, नाम तस्य द्रव्यादि लोपः कदाचित् स्यात् भेददृष्ट्या इति भेददृष्टिनिन्दापूर्वकम् अत्र तत्त्वोपदेशः सर्वत्र आत्मतत्त्वप्रकरणे श्रूयते। सम्यक्। अतः ऐक्यमेव अत्र ग्राह्यं, नाम परमात्मा आत्मा इत्येव ग्राह्यः। यत्तु उक्तं न विरुद्धगुणयोः अन्योन्यात्मत्व सम्भवः इति, तदपि उक्तं खलु। इदानीं जीवः अपहतपाप्मत्वादि विलक्षणः, परमात्मा तु अपहतपाप्मत्वादिगुणकः, अनयोः परस्परम् ऐक्यं कथं सम्भवति? विरुद्धधर्माश्रयत्वात् इत्युक्तं खलु। नायं दोषः विरुद्धगुणतया विरुद्धगुणतायाः मिथ्यात्वोपपत्तेः, इदमेव खलु आदितः वदन्ति आचार्याः। विरुद्धगुणवत्वं यद्भाति तन्मिथ्या, विरुद्धगुणवत्वं वस्तुतः नास्ति। इदानीम् अनुमानं कश्चन करोति, तत्र धूलीपटलं दृष्ट्वा अयं प्रदेशः वह्निमान् धूमवत्वात् इति वदति चेत् किं भवति? तत्र वह्निः सत्यो भवति वा? न भवति। यतः धूलीपटलं नाम धूमभ्रमेण केवलं तत्र
अनुमानं तेन कृतं वस्तुतः तत्र धूमवत्वं नास्ति प्रदेशे एवमेव विरुद्धधर्माश्रयत्वेन यदि भेदः साधनीयः तर्हि विरुद्धधर्माश्रयत्वं वास्तवं वा न वा इति प्रथमतः आलोचनीयम् धूलीपटलभ्रमवत् प्रकृतेपि विरुद्धधर्माश्रयत्वभ्रममात्रम् एवञ्च विरुद्धधर्माश्रयत्वमेव नास्ति चेत् कथं भेदसिद्धिः जीवः किञ्चिज्ञः परमात्मा सर्वज्ञः इति विरुद्धधर्माश्रयत्वं यदि स्यात् तदा अनयोः भेदः भवेन्नाम किन्तु तथा भेद एव नास्ति यतः निष्कृष्टचैतन्यमात्रं यदि गृह्णाति तदा किञ्चिज्ञत्वं वा सर्वज्ञत्वं वा चैतन्ये न तिष्ठति तत्र ज्ञानस्वरूपमात्रम् अवतिष्ठते एवञ्च विरुद्धधर्माश्रयत्वं तदा न भवति तदेव खलु तदुच्यते किमिति जहदजल लक्षणायां तृतीयः भागः जहदजः लक्षणा नास्ति परिशिष्टलक्षणा वा भवतु नाम तस्य वर्तते तत्र विशेषणत्यागे लक्षण एवञ्च विशेषणत्यागपुरस्सरं विशेष्यमात्रपरिशेषः यदि सम्पाद्यते तर्हि तत्र भेदः नावशिष्यते तादृश शुद्धचैतन्यं निष्कृष्टं शुद्धचैतन्यम् आदाय यदि पश्यामः तर्हि विरुद्धधर्माश्रयत्वं तत्र न भवति अतः भेदसिद्धिरपि न भवति यत् पुनरुक्तम् ईश्वराभावप्रसङ्गः इति तदसत् शास्त्रप्रामाण्यात् अनभ्युपगमाच्च इदानीम् ईश्वरस्य जीवत्वे ईश्वराभावप्रसङ्गः एवञ्च ईश्वरज्ञानार्थं शास्त्रप्रणयनमपि अनर्थक्यं मोक्षशास्त्रप्रणयनमपि ईश्वरस्वरूपबोधकं मोक्षशास्त्रप्रणयनम् अनर्थकं यतः ईश्वरः जीव एव जीवातिरिक्तो नास्ति अतः सर्वं व्यर्थम् इत्यदुक्तं तन्नास्ति अनभ्युपगमात् शास्त्रप्रामाण्याच्च नाम इतः पूर्वमपि एकवारम् आगतम् अधिकन्तु भेदनिर्देशात् इति तत्र द्वितीयाध्याये आगच्छति उपाधिविशिष्टरूपेण यदि पश्यति व्यवहारदृष्ट्या उपाधिविशिष्टतया यदि पश्यामः तर्हि जीवेश्वरयोः भेदः भवति तत्र अभेदो नोच्यते उपाधिविशिष्टवेषेण अभेदः नोच्यते उपाधिपरित्यागपुरस्सरम् अभेदः उच्यते खलु एवं रीत्या अभेदं यदि वदामः तर्हि ईश्वरस्य ईश्वरत्वहानिर्वा जीवस्य जीवत्वहानिर्वा नास्ति ईश्वरस्य जीवत्वं नोच्यते किन्तु ईश्वरजीवयोः स्वरूपैक्यम् उच्यते अनयोः यत् निष्कृष्टचैतन्यस्वरूपं वर्तते तत् स्वरूपम् एकमेव न तु भिन्नं विशिष्टरूपेण तु व्यावहारिकदशायां भवतु नाम भेदः व्यवहारसिद्ध्यर्थं किन्तु वास्तवस्वरूपं तु एकमेव इति सः अंशः जागरूकतया ग्राह्यः सम्यक् न हि ईश्वरस्य संसार्यात्मत्वं प्रतिपद्यते इत्यभ्युपगच्छामः ईश्वरस्य संसार्यात्मत्वं जीवभावः ईश्वरस्य इति नोच्यते किं तर्हि संसारिणः संसारित्व अपोहेन ईश्वरात्मत्वं प्रतिपादयिष्यति इति अत्र ईश्वरः नाम शुद्धचैतन्यस्वरूपम् इति ग्राह्यम् किं क्रियते संसारी यः जीवः तस्य संसारित्व व्यपोहेन संसारित्व निराकरणपुरस्सरं किं क्रियते शुद्धचैतन्यस्वभावः उपदिश्यते सम्यक् शुद्धचैतन्यात्मत्वं प्रतिपाद्यते न तु ईश्वरस्य जीवत्वं वा जीवस्य सतः उपाधिविशिष्टस्यैव ईश्वरत्वं वा नोच्यते संसारित्व अपोह पुरस्सरं शुद्धचैतन्यस्वभावत्वम् उपदिश्यते तद् ज्ञातव्यम् एवञ्च सत्यद्वैतेश्वरस्य अपहतपाप्मत्वादि गुणता विपरीतगुणता तु इतरस्य मिथ्या इति व्यवतिष्ठते सम्यक् इदमपि उक्तं खलु इदानीम् उपाधिविशिष्टस्य यत् अपहतपाप्मत्वादिकं श्रुत्या उच्यते किञ्चित् ज्ञत्वादिकं च यत् जीवस्य अनुभूयते तत्सर्वमपि उपाधिविशिष्टरूपेणैव
अत्र तु तत्त्वमस्यादिवाक्येन किं क्रियते उपाधिपरित्यागपुरस्सरं किञ्चिज्ञत्वं वा सर्वज्ञत्वं वा अभवतपाप्मत्वादिगुणवत्वं वा तद्वैपरीत्यं वा किमपि नास्ति शुद्धचैतन्यमात्रपरिशेषः अत्र बोध्यते यदप्युक्तम् अधिकार्यभावः प्रत्यक्षादिविरोधश्च इति यदि जीवस्य ईश्वरात्मत्वं तर्हि अधिकारी न भवति नाम इदानीं विधिः कं प्रति विधिः कर्तव्या इदानीं ज्योतिष्टोमेन स्वर्गकामो यजेत इति नियोगं कर्तुं कश्चन नियोज्यः अपेक्षते खलु इदानीं विधिः कं प्रति क्रियते यतः सर्वेपि जीवाः ईश्वराः ईश्वरत्वादेव ते नियोज्याः न भवन्ति के कः नियोज्यः भवति अनीश्वरः अनीश्वरः एव विधिषु भागं वहति ईश्वरस्तु विधिषु भागं न वहति विधे नाम नियोज्यो न भवति तर्हि विधेः अनर्थक्यम् इति आशङ्कितं खलु तदपि असत् कुतः असत् प्राक्प्रबोधात् संसारित्व अभ्युपगमात् तदेव उक्तं खलु विशिष्टरूपेण प्राक्प्रबोधात् प्रबोधो नाम आत्मतत्त्वसाक्षात्कारः आत्मतत्त्वसाक्षात्कारात् प्राक् संसारित्वमेव अङ्गीक्रियते तस्य जीवस्य ईश्वरत्वं नास्ति उपाधिविशिष्टरूपेण ज्ञानोत्पत्तेः प्राक् सः जीव एव तस्य ईश्वरत्वं नाभ्युपगम्यते उपाधिप्रहाणपूर्वकं तस्य वक्तव्यं तदेव अत्र वदन्ति तद्विषयत्वाच्च प्रत्यक्षादिव्यवहारस्य प्रत्यक्षादिलौकिकः व्यवहारः सर्वोऽपि एतादृशसंसारिविषयः नाम प्राक्प्रबोध अवस्थापन्नः जीवविशेषः वर्तते खलु तं जीवविशेषं प्रत्येव प्रत्यक्षादिव्यवहारः ज्योतिष्टोमादिव्यवहारः सर्वोऽपि यत्रत्वस्य इदं तर्हि इदं वैदिकं वा एतादृश अवस्थाभेदं परिकल्प्य प्राक्तन अवस्थायां सः संसारी तदा विधिनियोज्यो भवति प्रत्यक्षादिव्यवहारः तद्विषयः तदनन्तरं तु प्रत्यक्षादिव्यवहारो वा नियोज्यत्वं वा किमपि न भवति सः ईश्वर एव भवति इति कुत्रचित् वर्तते वा तत्र ज्ञानं ब्रह्मसाक्षात्कारम् अवधिं कृत्वा ब्रह्मज्ञानात् प्राक् संसारित्वं ब्रह्मज्ञानानन्तरम् असंसारित्वम् ईश्वरत्वम् इति कुत्रचित् प्रमाणमस्ति वा इत्युक्तौ अस्ति वेदे प्रमाणं यत्रत्वस्य सर्वमात्मैवाभूत् तत् केन कं पश्येत् इत्यादिना प्रबोधे प्रत्यक्षाद्यभावं दर्शयति प्रत्यक्षाद्यभावे श्रुतेरपि अभावप्रसङ्गः इति चेत् भवतु इदानीं किमस्ति तत्र श्रुतिद्वयमस्ति श्रुतं खलु यत्र हि द्वैतमिव भवति तदा इतरः इतरं पश्यति यत्र यस्मिन् काले द्वैतमिव भवति द्वितीयमस्ति इव भ्रमः यदा भवति जीवस्य तादृश संसारदशायां व्यवहारदशायाम् इतरः इतरं पश्यति प्रत्यक्षादिव्यवहारः सर्वोऽपि उपपद्यते श्रुत्यादिव्यवहारः सर्वोऽपि यत्र तु अस्य साधकस्य सर्वमात्मैव अभूत् आत्मव्यतिरिक्तं किमपि नास्ति इत्यभूत् आत्मसाक्षात्कारः सञ्जातः तदा तु कः कं केन पश्येत् कः पश्यति कं पश्यति केन पश्यति सर्वं ब्रह्मैव खलु एकमेव वर्तते चेत् किञ्चित् करणेन किञ्चित् विषयं पश्यति इति भेदः कल्पयितुं न शक्यते सम्यक् अतः तत्र ब्रह्मज्ञानम् अवधिं कृत्वा ततः प्राक् संसारित्वं तदनन्तरम् असंसारित्वम् इति व्यवस्था कर्तव्या श्रुतिप्रामाण्यादेव कर्तव्यम् इदानीं पुनः शङ्का आगता तस्य इदानीं ब्रह्मज्ञानोत्पत्त्यनन्तरं प्रत्यक्षादिव्यवहारः कोऽपि नास्ति सर्वं ब्रह्म एव अभूत् ब्रह्मव्यतिरिक्तं किमपि नास्ति अहमेव सर्वम् इत्यादिकं सञ्जातम् इदानीं तस्य प्रत्यक्षादिव्यवहारः एव न सम्भवति चेत् तर्हि श्रुतिरपि न सम्भवति इदानीं श्रुतेस्तु प्रामाण्यं वक्तव्यम् इदानीं प्रत्यक्षादिव्यवहारः सः लौकिकः व्यवहारः तस्य त्यागो भवतु नाम किन्तु श्रुतेरपि त्यागः स्यात् खलु श्रुतिरपि इदानीं श्रुतिः नाम कः शब्दराशिः सोऽपि आत्मभिन्नः खलु सर्वम् आत्मैव चेत् आत्मभिन्नत्वेन श्रुतिरपि नास्ति
इदानीं तत्र श्रुतेरपि अभावप्रसङ्गः तर्हि प्रत्यक्षादिवत् इति चेत् तत्र वदन्ति न इष्टत्वात् श्रुतेरप्यभावः इष्ट एव कदा अस्मिन् काले नास्ति संसारदशायां नास्ति यत्रत्वस्य सर्वमात्मैवाभूत् तत्र तस्य विषये किमपि नास्ति आत्मव्यतिरिक्तं श्रुतिरपि नास्ति तदेव श्रुतिरपि वदति अत्र पिता अपिता भवति इत्युपक्रम्य वेदा अवेदाः इति वचनात् इष्यते एव अस्माभिः श्रुतेरप्यभावः प्रबोधे कदा प्रबोधे सति श्रुत्यैव उक्तम् अत्र अस्यां दशायां पिता अपिता भवति सः पिता अपि अपिता संजातः भवति यतः सोऽपि आत्मैव तर्हि श्रुतिः वेदाः अवेदा भवन्ति वेदाः अपि अवेदाः संजाताः नाम ब्रह्मैव संजाताः इति ब्रह्म व्यतिरिक्तं किमपि नास्ति सर्वमपि संजातम् एवञ्च श्रुतेरप्यभावः नाम ब्रह्म भिन्नत्वेन ये ये प्रतिभासन्ते तेषां सर्वेषाम् अन्ततो गत्वा श्रुतेरपि अभावः इष्ट एव तस्याम् अवस्थायां ब्रह्मज्ञानदशायाम् कस्य पुनरयम् अप्रबोधः इति चेत् यस्त्वं पृच्छसि तस्य ते इति वदामः भगवद्गीतायामपि अयं विचारः आगच्छति तत्र 13 अध्याये तत्र क्षेत्रक्षेत्रज्ञ विभागयोगः खलु क्षेत्रज्ञं चापि मां विद्धि इति उपदिशति श्रीकृष्णः मामेव क्षेत्रज्ञं विद्धि इति तत्र अहमेव जीवः इतिवत् नाम सर्वेषु जीवभावेन दृश्यमानः अहमेव मद्व्यतिरिक्तो जीवो नास्ति इति परमात्मनः उपदेशः तत्र इदं सर्वं कथं अस्यैव विचारः तत्र इतोपि विस्तरेण कृतः प्रपञ्चः कृतः कथं जीवस्य ईश्वरत्वम् ईश्वरस्य जीवत्वम् इत्यादिकं विचार्य अज्ञानवशात् इदं सर्वम् आगच्छति इत्युक्तम् अज्ञानं वा कस्य वर्तते इदम् अज्ञानम् इत्युक्तौ यस्त्वं पृच्छसि तस्यैव इति पृच्छसि खलु पृच्छा नाम प्रश्नः कर्तव्यश्चेत् संशयो वा भ्रमो वा अथवा अज्ञानं वा किमपि वक्तव्यं खलु तदेव अज्ञानम् इदानीं संशयादि कारणं यद् अज्ञानं वर्तते सैव अविद्या सा अविद्या तवैव वर्तते इति प्रष्टुः तत्र उक्तवन्तः आचार्याः शङ्कराचार्याः तद्वदेव अत्रापि अप्रबोधः कस्य वर्तते लोके वदतु एकं दर्शयित्वा वदतु कस्य अयम् अप्रबोधो वर्तते इत्युक्तौ कस्य नास्ति इति वक्तव्यं सर्वे तथैव सन्ति पृच्छसि खलु त्वं प्रष्टुः तवापि अप्रबोध एव वर्तते तदेव वदति कस्य पुनरयम् अप्रबोधः इति चेत् यस्त्वं पृच्छसि तस्य ते इति वदामः ननु अहम् ईश्वरः एव उक्तः श्रुत्या यद्येवं प्रतिबुद्धोऽसि नास्ति कस्यचित् अप्रबोधः तत्र भाषणवत् अहम् अप्रबुद्धो वा अहमेव ईश्वरः इति श्रुतिर्वदति खलु इत्युक्तौ श्रुतिर्वदति यदि त्वम् अहमेव ईश्वरः इति जानासि नाम अनुभवे यदि तव आगच्छति तदा अप्रबोधो नास्ति यदा तु अप्रबोधः तदा श्रुत्युक्तम् ईश्वरत्वम् अज्ञानेन आवृतं वर्तते इति ज्ञातम् अयं विषयम् अत्र आचार्याः वदन्ति योऽपि दोषश्चोद्यते अविद्यया किल आत्मनः सद्वितीयत्वात् अद्वैतानुपपत्तिः इति सोऽप्येतेन प्रयुक्तः एवञ्च अज्ञानविषये किमपि ज्ञातव्यं चेत् किमपि नापेक्षते कश्चन अद्वैतस्य विषयस्य निन्दकः वा अथवा तस्य उपरि सन्देहाः आगच्छन्ति खलु अद्वैततत्त्वं कुतः नावबुध्यते इत्युक्तौ एतादृश अज्ञानवशादेव नावबुध्यते अत एव संशयाः आगच्छन्ति एवञ्च अज्ञानस्वरूपं ज्ञातव्यं चेत् अन्यत्र कुत्रापि न गन्तव्यं यस्य जीवस्य तत्त्वविषये भ्रमाः सन्ति अद्वैतं तत्त्वं ये अङ्गीकर्तुं नेच्छन्ति तेषामेव मनसि द्रष्टुं शक्यते इयम् अविद्या तदेव वदन्ति योऽपि दोषश्चोद्यते कैश्चित्
अविद्यया किल आत्मनः सद्वितीयत्वात् अद्वैतानुपत्तिः इति सोप्येतेन प्रयुक्तः एतेन अज्ञानदोषेण प्रयुक्तः अयम् तस्मात् आत्मे आत्मेति ईश्वरे मनोदधीत आत्मेत्येव ईश्वरे मनोदधीत ईश्वरे नाम परमात्मनि आत्मा इत्येव मनोधारणं कर्तव्यं नाम तथैव आलोचना कर्तव्या तथैव उपासनं कर्तव्यम् आत्मभिन्नत्वेन परमात्मा न ग्राह्यः आत्मत्वेनैव ग्राह्यः इति अस्य अधिकरणस्य समाप्तिः भवतु अत्र सन्देहाः सन्ति चेत् पृच्छन्तु मध्ये मध्ये कुत्रापि सन्देहाः आगच्छन्ति चेत् नो चेत् अग्रे गच्छामः अग्रिमम् अधिकरणं सन्ति वा सन्देहाः नास्ति महोदय। भवतु तर्हि अग्रिमं गच्छामः इदानीं ईषत् उपासनाविषयः एव विचारः चलति इति उक्तवन्तः खलु साधनाश्रितः एव विचारः इति किञ्च एतावत्पर्यन्तं ब्रह्मदृष्टिः कथं कर्तव्या नाम ब्रह्मविषयकश्रवणमननादिकं कथं कर्तव्यम् आत्मत्वेनैव कर्तव्यम् इत्युक्तं तत्र इदानीं तदतिरिक्त उपासनाविषये इदानीं चर्चा यथा परमात्मानम् आत्मा इति उपासीत तद्वत् मनोब्रह्मेत्युपासीत इत्यादि स्थलेपि मन आदीन् आत्मत्वेनैव उपासनीयाः मन आदयः इति शङ्कायां तत्र अधिकरणरचना क्रियते मनोब्रह्मेत्युपासीतेत्यध्यात्मम् अथाधिदैवतम् आकाशो ब्रह्मेति अत्र द्वयं वर्तते अध्यात्मं मनोब्रह्मेत्युपासीत अधिदैवम् आकाशो ब्रह्मेत्युपासीत मनोब्रह्म आकाशो ब्रह्म इति द्वयं वर्तते तथा आदित्यो ब्रह्मेत्यादेशः इति अन्यत्र वर्तते सयो नाम ब्रह्मेत्युपास्ते सः यः नाम ब्रह्म इत्युपास्ते नाम ब्रह्म नामैव ब्रह्म नामरूपम् इति भवति खलु यथा घटः पटः कुवलयः कंप्यूटर् इत्यादि नाम तन्नामैव ब्रह्म इति क्वचित् नाम ब्रह्मोपासनं विहितम् इत्येवमादिषु प्रतीकोपासनेषु संशयः किं तेष्वपि आत्मग्रहः कर्तव्यो वा न वा इति प्रतीकोपासना इति ज्ञायते खलु नाम इदानीं साक्षात् देवं द्रष्टुं न शक्नुमः अतः अस्माकं यत् दरीदृश्यते यत् प्रत्यक्षविषयमस्ति तदेव स्वीकृत्य तत्र आत्मदृष्टिः कर्तव्यः नाम ब्रह्मदृष्टिः ब्रह्म साक्षात् द्रष्टुं न शक्यते अतः किञ्चित् आलम्बनं स्वीकृत्य प्रतीकं स्वीकृत्य तत्र ब्रह्मदृष्टिः कर्तव्या इयं प्रतीकोपासना इत्युच्यते अत्र प्रतीकस्य प्राधान्येन उपासना भवति नाम उपासना कस्य भवति इदानीं पूजां स्वीकरोतु इदानीं गणपतेः बिम्बं सम्पाद्य पूजा क्रियते पूजा कस्य क्रियते बिम्बस्य क्रियते नाम बिम्बस्य अन्तः गणपतिम् आवाह्य बिम्बस्यैव खलु नाम आवाहितदेवता विशिष्टबिम्बस्यैव अर्चना एवञ्च प्रतीकस्य प्राधान्यं भवति प्रतीकोपासनेषु इदं बुद्धौ संस्थापनीयम् एवञ्च प्रतीकोपासनेषु प्रतीकस्य प्राधान्यम् इदानीं तस्य प्रतीकस्य आत्मत्वेन ध्यानं कर्तव्यं वा आत्मभिन्नत्वेन ध्यानं कर्तव्यं वा इति सन्देहः नाम अहमेव मनः तदेव ब्रह्म इति वक्तव्यं वा अथवा किञ्चित् मनः वर्तते खलु इदं मनः ब्रह्मैव इति ज्ञातव्यं वा इति उपासना कर्तव्या वा इति सन्देहः तत्र किं तेषु आत्मग्रहः कर्तव्यो वा न वा इति किं तावत् प्राप्तं तेष्वपि आत्मग्रहः एव युक्तः पूर्वमुक्तं खलु परमात्मनि आत्मग्रहः कर्तव्यः इति एवं विनिगमनाविरहात् सापि उपासना इयमपि उपासना सा परमात्मोपासना इयञ्च प्रतीकोपासना किञ्च प्रतीकोपासना उपासनेष्वपि प्रतीकोपासनेष्वपि
प्रतीकाः आत्मस्वरूपाः इत्येव तत्र उपासना कर्तव्या इति आगतम्। कस्मात् तत्र पूर्वपक्षिणः एव वदन्ति ब्रह्मणः श्रुतिषु आत्मत्वेन प्रसिद्धत्वात् प्रतीकानामपि ब्रह्मविकारत्वात् ब्रह्मत्वे ब्रह्मत्वे सति आत्मत्वोपपत्तेः इति तत्र काचन युक्तिः वक्तव्या खलु। इदानीं प्रतीकाः आत्मत्वेन ग्राह्याः इत्युक्तौ तत्र काचन युक्तिः वक्तव्या। कथं तस्य आत्मत्वम्? इदानीं ब्रह्मणि तु आत्मशब्दप्रयोगः वर्तते इत्यादिकम्। अत्र तु मनोब्रह्मेत्युपासीत इत्यत्र आत्मशब्दप्रयोगः कोऽपि नास्ति। तर्हि मन आदीन् आत्मत्वेन कथं गृह्णाति इत्युक्तौ तत्र एवमस्ति। पूर्वाधिकरणे किमुक्तं? जीवब्रह्मणोः भेदो नास्ति इत्युक्तं खलु। जीवब्रह्मणोः भेदो नास्ति, ब्रह्मैव जीवः। एवञ्च जीवब्रह्मणोः भेदाभावात् मन आदीनां प्रतीकानां ब्रह्मविकारत्वात् ते सर्वेपि ब्रह्मविकाराः ब्रह्मणः सकाशादेव उत्पन्नाः। तर्हि विकारविकारिणोः भेदो न भवति। इदानीं मृत्पिण्डस्य घटस्य भेदः वक्तुं शक्यते वा? नास्ति। तस्यैव आकारविशेषः। एवं तन्तूनां पटस्य च भेदः नास्ति। आतानवितानतन्तवः एव पटः। एवञ्च विकारविकारिणोः भेदाभावात् इदानीं किं सञ्जातं? जीवाभिन्नं ब्रह्म, ब्रह्माभिन्नञ्च ब्रह्मविकारजातं मन आदिकं सर्वमपि। एवञ्च तदभिन्नाभिन्नस्य तदभिन्नत्वनियमः श्रुतं खलु। तदभिन्नाभिन्नस्य तदभिन्नत्वमिति। तदभिन्नः नाम जीवाभिन्नं ब्रह्म, ब्रह्माभिन्नञ्च ब्रह्माभिन्नश्च अयं प्रपञ्चः, मन आदिकं सर्वमपि ब्रह्माभिन्नम्। एवञ्च ते सर्वेपि प्रतीकाः जीवाभिन्नाः भवन्ति। कुतः? जीवाभिन्न ब्रह्माभिन्नत्वात्। अवगतम्? अयं नियमः अवगतः खलु। तदभिन्नाभिन्नस्य तदभिन्नत्वनियमः अनेन अवगतं वा? एवञ्च एतादृश नियमानुसारेण किं सञ्जातं? ते सर्वे प्रतीकाः आत्मस्वरूपाः। एवञ्च तत्र सर्वत्रापि आत्मदृष्टिः कर्तव्या इति तत्र पूर्वपक्षः आगतः। एवं पूर्वपक्षे सति सिद्धान्तः उच्यते। एवं प्राप्ते ब्रूमः न प्रतीकेषु आत्ममतिं बध्नीयात्। प्रतीकेषु आत्ममतिं न बध्नीयात्। आत्मदृष्टिः न कार्या। कुतः? न हि सः उपासकः प्रतीकानि व्यस्तानि आत्मत्वेन आकलयेत्। इदानीं बहवः प्रतीकाः सन्ति। सर्वान् प्रतीकान् विकलान् व्यस्तान् आत्मत्वेन कथं ग्रहीतुं शक्नोति? नास्ति। किञ्च कुत्रापि उपासनास्वरूपप्रदर्शकेषु वाक्येषु आत्मशब्दप्रयोगो नास्ति। मनः आत्मा इति आत्मशब्दप्रयोगः तत्र नास्ति। मनो ब्रह्मा इति वर्तते। नाम मनो ब्रह्मा इत्येव आकारः स्यात्, मनः आत्मा इति आकारः न स्यात् तत्र। तथा प्रदर्शनं कुत्रापि नास्ति। सम्यक् उपासना नाम एवं रीत्या उपासना कर्तव्या इति किञ्चित् प्रदर्शनं भवति खलु। प्रदर्शनवेलायां श्रुतौ कथम् उपदिष्टं? मनो ब्रह्मा इत्येव उपदिष्टम्। आत्मस्वरूपभूतं मनः ब्रह्मा इति कुत्रापि नोक्तं तत्र। अतः तथा नैव कर्तव्यम्। उपासकः प्रतीकम् आत्मत्वेन न गृह्णाति, कुत्रापि न गृह्णाति। कुत्रापि पूजापाठादिषु पश्यतु, कोऽपि प्रतीकम् आत्मत्वेन न गृह्णाति। सम्यक्। यत्पुनः ब्रह्मविकारत्वात् प्रतीकानां ब्रह्मत्वं ततश्च आत्मत्वम् इति तदसत्। तदभिन्नाभिन्नस्य तदभिन्नत्वनियमः उक्तः खलु, तदसत्। प्रतीकाभावप्रसङ्गात् विकारस्वरूपोपमर्देन हि नामादिजातस्य ब्रह्मत्वमेव आश्रितं भवति। इदानीम् अत्र रूपद्वयं अस्माभिः प्रकारद्वयं वर्तते। इदानीं यावत्पर्यन्तं घटः कम्बुग्रीवादिस्वरूपेण दृश्यते तावत्पर्यन्तं तस्य नाम किं? घटः। यदा तु ध्वस्तः भवति तदा तस्य नाम किं भवति? मृत्।
नाम उत्पत्तेः प्राक् ध्वंसानन्तरञ्च तस्य मृतिति नाम। यदा तु घटाकारेण भवति कम्बुग्रीवाद्याकारेण तदा तु मृत् मृत् इति नोच्यते। मृदमानय इति कोऽपि न वदति। किं वदति? घटमानय इत्येव वदति। कुतः? आकारविशिष्ट नाम क्वचित् आकारविशेषे वर्तते। अतः यद्यपि मृदेव किन्तु आकारविशेषे वर्तते इति कृत्वा तस्य घट इत्येव नाम। कदा तत्र मृद्घटयोः ऐक्यं सम्पूर्णैक्यं कदा आगच्छति? स्वरूप उपमर्दे सति, स्वरूपनाशे सति। एवमेव विकारब्रह्मणोः एकत्वं तदैव भवति यदा विकारस्वरूपोपमर्दः भवति। नाम विकारस्य ब्रह्मणि लयः यदा भवति तदा विकारब्रह्मणोः ऐक्यं वक्तुं शक्यते। तावत्पर्यन्तं विकारब्रह्मणोः ऐक्यं नास्ति। किञ्च अत्र पश्यतु, अत्र मृद्घटयोरिव परिणामः नास्ति ब्रह्म प्रपञ्चयोः, किन्तु शुक्ति रजतयोरिव शुक्तिरूप्ययोरिव विवर्तभावः अत्र वर्तते। नाम ब्रह्मैव प्रपञ्चाकारेण भाति। नाम ब्रह्म अन्याकारेण भवति चेत् परिणामः, किन्तु अन्याकारेण न भवति, अन्याकारेण भाति, केवलं दृश्यते, अतः विवर्तः इति उच्यते। सम्यक्। विवर्तदशायां किं भवति? कदा भवति नाम ऐक्यं तत्र इत्युक्तौ भ्रमकाले दृश्यमानं रजतं यदा नेदं रजतमिति निषेधेन अपगच्छति, स्वरूपोपमर्दः यदा भवति तदा इदमेव शुक्तिरेव रजतम् इति दृष्टं। शुक्तिरेव रजतं, न तु तत्र रजतम् अस्ति, अपि तु शुक्तिरेव रजतम् इत्युच्यते। शुक्तिरेव रजतम् इति कदा भवति? निषेधानन्तरं। नाम रजतस्य रजतभ्रमनिवृत्त्यन्तरमेव शुक्तिरेव रजतम् अभात्। एवञ्च शुक्तिरेव रजतम् अभात् इति ऐक्यप्रतीतिः भ्रमनिवृत्तौ सत्यामेव भवति। एवञ्च विकारजातं सर्वं ब्रह्मैव इति कदा भवति इत्युक्तौ विकारस्वरूपोपमर्दपुरस्सरम् अद्वितीयज्ञानं यदा भवति तदा एव इदं सर्वं यदयम् आत्मा सर्वं खल्विदं ब्रह्म विकारजातं सर्वं ब्रह्मैव इति तदा भवति। एवञ्च प्रथमतः विकारस्वरूपोपमर्दः स्यात्, किन्तु सद्यः किमस्ति? प्रतीकं दृश्यते। तत्र प्रतीकं यदि वर्तते, प्रतीकः यदि वर्तते तदा एव तत्र उपासना सम्भवति। एवञ्च प्रतीकस्य स्वरूपोपमर्दात् प्रागेव उपासना नाम सम्भविष्यति। प्रतीकस्य स्वरूपोपमर्दानन्तरं प्रतीकब्रह्मैक्यं सम्भवति। एवञ्च प्रतीकस्य स्वरूपोपमर्दात् प्राक् तत्र ऐक्यं वक्तुं न शक्यते, स्वरूपैक्यं वक्तुं न शक्यते। अतः तदभिन्नाभिन्नस्य तदभिन्नत्वनियमः अत्र नास्ति। ब्रह्माभिन्नः प्रपञ्चः तदैव भवति यदा सर्वमपि गत्वा ब्रह्मणि लीनं भवति। प्रकृते तु तथा नास्ति, तत्र स्वरूपं दृश्यते, प्रपञ्चस्वरूपम्। अतः एतावता ऐक्यं तत्र न स्वीकार्यं भवतु। प्रतीकाभावप्रसङ्गात् विकारस्वरूपोपमर्देन हि नामादिजातस्य ब्रह्मत्वमेव आश्रितं भवति। स्वरूपोपमर्दे च नामादीनां कुतः प्रतीकत्वम् आत्मग्रहो वा? तेषां स्वरूपोपमर्दे सति यदि विकाराणां सर्वेषां स्वरूपोपमर्दः जातः, सर्वं खल्विदं ब्रह्म इति जातं, तदा उपासनादिकं कुतः? नाम इत्येव नास्ति, उपासीत इत्येव नास्ति, किमपि नास्ति, उपासनायाः अपेक्षैव नास्ति। स्वरूपोपमर्दात् प्राक् तु उपासनायाः अपेक्षा वर्तते, तदा तु ऐक्यं नास्ति। अतः अत्र उक्तरीत्या सः न्यायः नागच्छति। न च ब्रह्मणः आत्मत्वात् ब्रह्मदृष्ट्युपदेशेषु आत्मदृष्टिः कल्प्या कर्तृत्वाद्यनिराकरणात् कर्तृत्वादि सम्यक् भवतु। इदानीं पुनः प्रकारान्तरेण पुनः संशयं करोति। इदानीं मनोब्रह्म इत्युक्तं खलु, मनः ब्रह्म इत्युक्तम्।
ब्रह्म नाम कः इत्युक्तौ जीव एव ब्रह्म इति पूर्वम् उक्तम्। एवञ्च मनसि ब्रह्मदृष्ट्युपदेशः ब्रह्मदृष्टिविधानम् उच्यते चेत् तर्हि जीवदृष्टिविधानमेव सः। यदि ब्रह्मैव जीवः तर्हि मनसि ब्रह्मदृष्टिः कर्तव्या इत्युक्तौ मनसि आत्मदृष्टिः कर्तव्या इत्यपि खलु आगच्छति। अवगतम्? इदानीं किञ्चित् कञ्चन आदाय नाम कञ्चन पदार्थमान् आदाय अयं घट इति विजानीयात् इत्युक्तम्। अयं घट इति विजानीयात् इत्युक्तौ अयं कुम्भ इति न विजानीयात् इति आगच्छति वा? कुम्भः घटः इति पर्यायपदद्वयम्। अतः अयं घट इति विजानीयात् इत्युक्तौ अयं कुम्भ इति विजानीयात् इत्यपि उक्तमेव भवति। तत् पृथक् वक्तव्यं नास्ति। एवमेव नाम ब्रह्म इत्युक्तौ ब्रह्मैव जीवः इति कृत्वा नामो जीवः नामैव आत्मा इत्युक्तं भवति खलु इत्युक्तौ तथा नास्ति। अत्रापि तदेव ग्राह्यं। जीवब्रह्मणोः ऐक्यं कदा भवति? प्रबोधे सति। पूर्वमेव उक्तं खलु प्रबोधात् प्राक् जीवब्रह्मणोः ऐक्यं नास्ति। यावत्पर्यन्तं प्रबोधो नास्ति तावत्पर्यन्तं जीवब्रह्म ऐक्यं नास्ति। अतः नाम ब्रह्म इत्युक्तौ नाम ब्रह्म इत्येव ज्ञातव्यं। नाम जीवः नाम आत्मा इति पर्यन्तं न गन्तव्यं। यदा तु प्रबोधः जातः तदा उपासनानाम् अपेक्षैव नास्ति। उपासना नैव कार्या। अयं विचार एव नागच्छति, उपासना एव नागच्छति। सम्यक्। एवञ्च प्रबोधात् प्राक् ऐक्यं नास्ति। अतः तत्र आत्मोपासनादिकं किमपि न भवति। प्रबोधे सति तु उपासनैव नापेक्षते। सम्यक्। एवं रीत्या अतः प्रतीकेषु आत्मदृष्टिः न कार्या इति। अतश्च उपासकस्य प्रतीकैः समत्वात् आत्मग्रहो नोपपद्यते। एवञ्च अत्र प्रतीकं वा भवतु उपासको वा भवतु द्वयं समानमेव, उभयं ब्रह्मभिन्नमेव। उपासना वेलायां प्रतीकं यथा ब्रह्मभिन्नं तद्वत् उपासकः जीवोऽपि ब्रह्मभिन्न एव। अतएव अतश्च उपासकस्य प्रतीकैः समत्वात् आत्मग्रहो नोपपद्यते। आत्मग्रहः न कर्तव्यः। न हि न हि रुचकस्वस्तिकयोः इतरेतरात्मत्वमस्ति। सुवर्णात्मना तु ब्रह्मात्मना एकत्वे प्रतीकाभावप्रसङ्गम् अवोचाम। अतो न प्रतीकेष्वात्मदृष्टिः क्रियते। इदानीं परस्परम् एकत्वं नास्ति। इदानीं पश्यतु, इदानीम् अस्माकं निकटे किञ्चित् ईषत् सुवर्णपिण्डः कश्चन वर्तते। तं सुवर्णं स्वीकृत्य कस्यचित् सुवर्णकारस्य निकटे गत्वा तस्मै दत्वा अनया ब्रेस्लेट् करोतु इति मया उक्तं। सः किं कृतवान्? ब्रेस्लेट् न कृतवान्, अपि तु कण्ठहारं कृतवान्। अहं पृच्छामि, मया ब्रेस्लेट् इत्युक्तं, त्वया कण्ठहारः कृतः, कुतः एवं कृतं? पुनः करोतु, पुनः निर्माय ददातु इति वदामि खलु। इदानीम् एवं पश्यतु, सः वदति, भोः ब्रेस्लेट् अपि सुवर्णमेव, कण्ठहारोऽपि सुवर्णमेव, उभयोः सुवर्णाभिन्नत्वात् परस्परम् अभेदो वर्तते। सुवर्णं कण्ठहारः उभयम् एकमेव, सर्वमपि सुवर्णमेव इति सः वदति चेत् अस्माभिः किं क्रियते? तर्हि रूप्यकं न दीयते, फ्री ददातु इति स्वीकृत्य गम्यते खलु। एवमेव कुर्मः। प्रकृतेऽपि एवमेव अस्ति। उभयं ब्रह्मविकारवत् गृह्णातु। इदानीं जीवोऽपि कश्चन ब्रह्मविकारः, प्रतिबिम्बरूपः। एवं प्रतीकाः अपि ब्रह्मविकाररूपाः। अनयोः परस्परम् एकत्वं नास्ति। नाम प्रतिबिम्बस्य जीवस्य च परस्परम् एकत्वं न। ब्रह्मात्मना तु सर्वमेकम् इति वक्तव्यं। यथा सुवर्णात्मना सर्वमेकं, किन्तु तदा कदा भवति तत् इत्युक्तौ सर्वम् अग्नौ प्रक्षिप्य केवल सुवर्णवद् यदा क्रियते तदा सर्वमेकं भवति।
यावत्पर्यन्तं स्वरूपम् अवतिष्ठते तावत्पर्यन्तु परस्परं भिन्नमेव खलु। एवमेव प्रतीकाः अन्ये जीवः अन्यः, अतः उपासकः प्रतीकम् आत्मत्वेन न ग्राहयेत्, आत्मत्वेन तत्र दृष्टिः न कर्तव्या इति। यदि ब्रह्मविषयकश्रवणादिकं क्रियते तर्हि तत्र आत्मदृष्टिः कर्तव्यः। यत्र तु प्रतीकोपासनादिकं क्रियते मनोब्रह्म आदित्यो ब्रह्म इत्यादि, तत्र तु आत्मभेददृष्टिरेव अपेक्षते, आत्मदृष्टिः तत्र न कर्तव्या। क्वचित् अहङ्ग्रहोपासनानि भवन्ति, तत्र अहङ्कारः एव आलम्बनं भवति, मनः आलम्बनं न, मनसः स्थाने अहङ्कारः अहमित्येव आलम्बनं, तत्र आकाशादिदृष्ट्या उपासनं भवति, अहङ्ग्रहोपासनम् इत्युच्यते। अहङ्ग्रहोपासनेषु अहमित्येव बुद्धिः कर्तव्या, तत्र अहमित्येव प्रतीकमिति कृत्वा तत्र अन्या गतिः। अन्यत्र तु मन आदि प्रतीकोपासनेषु तत्र भेददृष्टिरेव कर्तव्यः, भेददृष्टिरेव कार्या। सम्यक्। एवञ्च अत्र अधिकरणम् एवं परिसमाप्तं भवति। संशयाः केऽपि सन्ति चेत् पृच्छन्तु। सन्देहाः केऽपि न सन्ति खलु? नास्ति महोदय। तर्हि अत्र स्थापयामः। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि यः सर्वविद्यास्वरूपाङ्गाम् शारदां प्रणमाम्यहम्, शारदां प्रणमाम्यहम्।